श्रीमद्भागवतम् अद चतुर्थोऽध्यायः अद चतुर्दशोऽध्यायः। मैत्रेय उवाच भृग्वादयस्ते मुनयो लोकानां क्षेमदर्शिनः कोऽब्धर्यसति वै नृणां पश्यन्त पशुषां यथा वीरमातारमाहूय सुनीता ब्रह्मवादिनः प्रकृत्य सम्मतं वेनम् अप्यषिञ्जन् पतिं भुवः श्रुत्वा नृपासनगतं वेनमद्युग्रशासनं निरुर्तस्य सत्य सद्भद्रस्ता इवागवः स आरूढन् नृपस्तान उन्नतोष्ट विभूतिभिः अवमेने महाभागान् सप्त सम्भावितस्वतः एवं मदान्ध उत्सिक्तो निरङ्कुश इव द्विपः पर्यटन् रथमास्ताय कम्बयन्निवरोतषि न यष्टव्यं न दातव्यं न होतव्यं त्रिजा क्वचित् इति न्यवारयत् धर्मं वीरिकोशेन सर्वशः वेनस्यावेक्षमुनयो दुर्वृत्तस्य विचेष्टितं विवृश्य लोकव्यसनं कृपयोचो स्म सदृणः अपोवयत प्राप्तं लोकस्य व्यसनं महत् तारुण्युपयतो दीप्त इव तस्कर बालयोगो अराजकभयादेश कृतो राजा तदर्कनः तदोऽप्यासीद्भयं तस्य कथं स्यात् स्वस्तितेगिनाम् अहेरिव भयपोष पोषकस्याभ्यनर्दत् पृत् वेन प्रकृत्यैव कलकः शुनीता गर्भशम्भवः निरूपित प्रजापाल स जिकांशति वै प्रजाः तथापि स्वान्त्वयो मामुं नास्मांस्तत्पादकं स्पृशेत् तद्विद्वद्भिरशद्वृद्धो वेणोष्मापि कृतो नृपः शान्विदो यदि नो वाचं न कृकीर्षति अधर्मकृत् लोकदिग्घार सन्तप्तं तकिष्याम स्वतेजसा सायैनं मुनयो कूढमन्यवः उपभ्रजा ब्रुवन्वेनं शान्तयित्वा च शामभिः मुनयवोचुको प्रभवद्यनिबोधये तत्यद्ये विज्ञापयामभोः आयोऽसि बलकीर्तीनां तव दाद विवर्तनं धर्म आशरितपुंसां वाङ्मनःखाय बुद्धिभिः लोकान् विशोकान् विदरयत् यदानन्द्ययमशङ्गिना स देमा विनशेद्वीर प्रजानां क्षेमलक्षणः यस्मिन् वरश्चे नृपतिः ऐश्वर्यादवरोपति राजन् शाद्वमाद्येभ्यश्चोरादिप्य प्रजा नृपः रक्षन् यदा बलिं गृह्णन् निकप्रेत्य च मोदते यस्य राष्ट्रे पुरे चैव भगवान् यज्ञपूरुषः इच्छते स्वेन धर्मेण जनैर्वर्णाश्रमान्वितैः तस्य राज्ञो महाभागः भगवान् भूतभावनः परिदुष्यति विश्वात्मा दिष्टतो निजशासने तस्मिन् तुष्टे किमप्राप्यं जगदामीश्वरेश्वरे लोकाशबालोके तस्मै हरन्ति बलिमातृताः तं सर्वलोकामरयज्ञशङ्क्रकं त्रयीमयं द्रव्यमयं तपोमयं यज्ञैर्विचित्रै यजतो भवायते राजन् स्वदेशान् अनुरोद्धुमर्गसे यज्ञेन युष्मद्विषये द्विजादिभिः वितायमानेन सुराकलाहरेः स्विष्टाशु दुष्टा प्रतिशन्ति वाञ्छितं तत्तेलनं नार्गस वीरचेष्टितं वेन उवाच बालेशा बदयूयं वा अधर्मे धर्ममानिनः ये वृद्धितं पतिं कृत्वा जारं पतिम् उपासते अवजानन्त्यमे मूढा नृपरूपीणमीश्वरं नानुविन्दन्ति ते पत्रम् इह लोके परत्र च को यज्ञपुरुषो नाम यत्र वो भक्तिरीदृशी भद्रो स्नेहवितूराणां यदाचारे योषिता विष्णुर्विरिञ्जो गिरिश इन्द्रो वायुर्यमो रविः पर्जन्योदनदः सोम क्षीरग्निरिरव भाम्बदिः।